चरणं शरणं गच्छामि। मार्च् मासाय मासिकपत्रम् इदं P3Y मासिकपत्रस्य संस्कृतभाषायाम् अनुवादः अस्ति। P3Y शिक्षिका वा प्रेरका श्रीमती भारतीया महोदया तत्त्वावधाने कुर्वन् इदं मासिकपत्रम् 1 मार्च 2025 तारिकात् 1 अप्रैल 2025 तारिकापर्यन्तम् इदं सम्पूर्णमासं भवतः सर्वान् जनान् परमजीयः शक्त्या महन्ति लाभा लभ्यन्ताम्। पत्रस्य पूर्वाणि 8 वाक्यानि सन्ति। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। 9वें वाक्य वदिष्यन्ति। हे परम जी, इदं मार्च मासस्य मासिकपत्रे स्वशक्तिं यच्छ। अधुना इदं पत्रं कृत्वा इदं सम्पूर्णमासम् अतीव सुखकारी भवतु इति भवते निवेदनम् अस्ति। परम जी, इदम् आगामी मासं मम व्यापार व जीविका हेतु अतीव सुखकारी भवतु। अतीव आय एधताम्, अभिवृद्धि एधताम्, यथोचित प्रकारेण धनार्जनं करवाणि, उचित प्रकारेण व्ययं करवाणि, किञ्चित् धनं सञ्चयम् अपि करवाणि, अर्जित धनस्य किञ्चित् धनं P3Y प्रचारे प्रसारे अपि व्ययं कर्तुं शक्नोमि। परिश्रमेण अर्जितं धनम् अपव्यये, औषधिशुल्के, चिकित्सकस्य शुल्के अपव्ययं न भवन्तु। मम शस्यवर्धने पशुपालने च P3Y कृत्वा भूरि लाभाः भवन्तु। केनापि कारणेन भूतः ऋणात् शीघ्रं मुक्तं भवामि। निमज्जितं धनं शीघ्रं प्रत्यावर्तत। विपण्याः मन्द्याः प्रतियोगितायाः ऋतोः केनापि दुष्प्रभावं मम व्यापारे वा जीविकोपार्जने न भवन्तु। एतत् हेतु प्रति रविवासरे प्रातः 11 भूयमाना लाइव ऑनलाइन व ऑफलाइन P3Y लक्ष्मी समृद्धि कक्षे अवश्यम् उपस्थितं भविष्यामि। अपि च गूगल मीटे भूयमाना P3Y लक्ष्मी समृद्धि अनुसन्धान कक्षासु उपस्थितं भूत्वा अहम् अतीव सुखिनः धनिनः भवामि इति शक्तिं मां प्रयच्छ। ऋतुपरिवर्तनस्य दुष्प्रभावेण आपदाविपदया सर्दी, कासः, कफः आदि संक्रामक विषाणुभिः संक्रमणेन सुरक्षार्थं ऋतोः सम्बन्धी अन्यरोगेण सुरक्षार्थं रोगप्रतिरोधकक्षमताम् एधार्थं परं विभूतिं धारयित्वा परं प्रतीकं वा परं शक्तिजलं परं स्नानजलेन सह मिश्रितं कृत्वा स्नानविधिं तथा परं तैलं प्रयोगं करिष्यामि। अन्य केनापि रोगेण सुरक्षार्थं 30 मार्च 2025 अन्ते रविवासरे सायं 7 P3Y रोग निवारण कक्षां तथा गूगल मीटे भूयमाना P3Y रोग निवारण अनुसंधान कक्षे अवश्यम् उपस्थिष्यामि। परम जी, आगामी मार्च मासस्य सर्वाः उत्सवाः P3Y प्रभावेण भूरि सुखकारी भवन्तु इत्यर्थे सर्वेषाम् उत्सवानां कक्षासु अवश्यम् उपस्थिष्यामि। परम जी, अस्मिन् मासे भवमाना होलिकोत्सवम् अपि भूरि सुखकारी भवतु। नकारात्मक ऊर्जात् सुरक्षा हेतु P3Y होलिका दहन कक्षां तथा धुलेंडी उत्सवं कक्षां 13 मार्च 2025 परमधामम् आगत्य अवश्यम् उपस्थिष्यामि। P3Y होलिका दहन विशेष कक्षाम् उपस्थितं भूत्वा स्वसुरक्षार्थं परं विभूतिं स्वगृहे, आवासे, आपणे, वाहने, संग्रहकक्षे, कार्यालये अवश्यं भंस्यामि। अस्मिन् दिने विनिर्मितं विशिष्टसुरक्षाजलं स्वगृहे, आपणे, कार्यालये विक्रीत्वा नकारात्मक-ऊर्जायाः दोषेण अपि च सुरक्षितं भविष्यामि। परम जी, अस्मिन् मासस्य विशेष कक्षा P3Y परमधाम स्थापना दिवस कक्षा या 30 मार्च 2025 वर्षे अस्ति। अस्मिन् विशेष उत्सवे
परमधामम् आगत्य स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। जनानाम् अपि परामर्शं दास्यामि यत् 1337 सेक्टर 19 फरीदाबाद नगरे स्थितं परमधामे परमजीः अधिकतमं शक्तिं वर्तते। परमधामम् आगत्य कक्षे उपस्थिता भवेता मानसिक शान्तिं प्राप्नोति। प्रतिबन्धितकार्याणि निर्विघ्नं शीघ्रं पूर्णं भवन्ति। धनसमृद्धि एधन्ते महती इच्छापूर्तिशक्ति तथा रोगनिवारणशक्ति प्राप्नोति। परमजी अस्मिन् स्थापनादिवसात् आगामि स्थापनादिवसपर्यन्तं नियमितरूपेण परमधाम 1337 सेक्टर 19 फरीदाबाद नगरे आगत्य स्वेच्छापूर्तिशक्तिं स्वास्थ्यनिरोगिताशक्तिं धनसमृद्धि ज्ञानबुद्धिलाभार्थं परमधामे स्थितं चतुर्णां धामानां लाभं प्राप्स्यामि। 30 मार्च 2025 तारिकात् आरभ्यमाणा चैत्रनवरात्राणां सर्वान् दिनान् अधिकतमं सुखकार्यं नवरात्रिविशेषकक्षा परमधामम् आगत्य वा आन्लैन् कक्षे अवश्यम् उपस्थिष्यामि। अस्मिन् नवरात्रि उत्सवे माँ दुर्गा अधिकतमं प्रसिद्धं कर्तुं तथा स्वपरिवारस्य सदस्याभिः इच्छापूर्तिशक्तिं लभ्यार्थं यथासम्भव स्वगृहे आवासे आपणे कार्यालये P3Y आन्लैन् वा आफ्लैन् कक्षानाम् आयोजनं करिष्यामि। P3Y प्रचारस्य अधिकतमं लाभं लभ्यार्थं कस्मिंश्चित् मित्रस्य वा परिचितस्य गृहे P3Y नवरात्रिकक्षायाः आयोजनं करिष्यामि। परमजी पितॄणाम् आशीर्वादम् अनुकूलता च मम परिवारे सदैव भवन्तु। प्रतिबन्धितकार्याणि शीघ्रं पूर्णं भवन्तु। पितरः तृप्तं भूत्वा वंशजनानाम् आशीर्वादं यच्छत्। अपि च केनापि प्रकारस्य भाग्यदोषात्, परिस्थितिदोषात्, कुदृष्टिप्रभावात्, मायावीशक्तिप्रभावात्, विरोधिनां कुप्रभावात्, ग्रहदोषात्, वास्तुदोषात्, कालसर्पदोषनिवारणार्थं P3Y सजीव अमावस्या कक्षां 29 मार्च 2025 अवश्यम् उपस्थिष्यामि। अधिकतमं लाभार्थं यथासम्भव स्वगृहे P3Y अमावस्या गूगल मीट कक्षायाः आयोजनं करिष्यामि। परमजी प्रचारस्य अधिकतमं शक्तिं प्राप्यार्थम् एतानि सर्वाणि कक्षाणि स्वयम् उपस्थितं भवामि। अन्येषाम् अपि कक्षे स्व उपस्थितिं करणाय सूचनां दास्यामि। अन्यान् जनान् अपि P3Y कृत्वा सुखी जीवनस्य माध्यमं प्राप्नुवन्तु। परमजी P3Y कृत्वा अहम् आत्मविश्वासी भवामि, स्थितबुद्धि भवामि। बहवः P3Y प्रचारं कृत्वा मम वाचनक्षमता एधै। परमजी मह्यं शब्दानि यच्छ, वाणीं यच्छ, मनोबलं यच्छ, येन अहम् अज्ञातेषु जनेषु अपि P3Y निमन्त्रणपत्रेण P3Y गुड्लक् कार्डेन भूरिः प्रचारं कर्तुं शक्नोमि। जनान् P3Y वेल्फेयर फाउण्डेशन् यूट्यूब चैनल तथा P3Y NCR इंडिया फेसबुक माध्यमे प्रतिदिनं प्रातः 11 वादने सायं 7 वादने च भूयमाना इलेक्ट्रानिक् माध्यमेन कक्षायाः सूचनाम् अपि दास्यामि वा चैनलम् अनुसरणं कर्तुं हेतु प्रोत्साहितं करिष्यामि। परमजी मया प्रशिक्षितानां जनानाम् अपि सर्वाः कार्याः सफला भवन्तु, येन परमजीः पराशक्ति यशं सम्मानम् एधेतां मम अपि मानम् एधै। परमजी मम विद्यार्थीजीवनं तथा मम सन्तानानां विद्यार्थीजीवनवृत्ति भूरि सफला भवन्तु, सुखकारी भवन्तु। एतस्मिन् सत्रस्य वार्षिकपरीक्षासु अधिकतमम् आत्मविश्वासी भवामि। अध्यापकानां मित्राणां च अधिकतमं सहयोगं लभै। अध्ययने अतीव परिश्रमं करवाणे, प्रतिदिनं विद्यार्थिनिवेदनं पठामि च। एतस्मिन् वार्षिकपरीक्षासु मम मनोबलम् एधै, चित्तस्य एकाग्रता एधै, बुद्धिशक्ति स्मरणशक्ति च एधावहि। एतत् सत्रम् अतीव सफलं सुखकार्यं च भवतु। P3Y मासिक पत्रिका कैलेंडरानुसार
एतस्मिन् मासे भूयमाना सर्वाः P3Y कुशलविद्यार्थिकक्षासु अनुसन्धानकक्षासु उपस्थितं भूत्वा स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। वार्षिकपरीक्षोपरान्त स्व-P3Y अनुभवान् परमधामम् आगत्य वा दृश्य अथवा श्रवण इलेक्ट्रानिक् माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। मार्च् मासस्य सर्वाणि P3Y उत्सवानि बहवः सुखानि भवन्तु। एतत् हेतु P3Y चतुर्थी कक्षा, P3Y एकादशी कक्षा, P3Y फाल्गुन पूर्णमासी कक्षा स्व इच्छापूर्ति हेतु अवश्यम् उपस्थिष्यामि। परमजी भवतः कृपया P3Y प्रभावेण च मम फरवरी मासम् अतीव सुखकारी अभवम् इत्यर्थे धन्यवाद परमजी, धन्यवाद परमजी, धन्यवाद परमजी। वर्ष 2025 फरवरी मासस्य सर्वान् सुखद सुन्दरान् अनुभवान् धरोहर पुस्तके लेखिष्यामि। दृश्यतः अथवा श्रवण इलेक्ट्रानिक् माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। परमजी नियमित P3Y कृत्वा एतत् मार्च् मासम् अपि पूर्वमासेनापि अधिकतमं सुखारि भवतु इदं मम इच्छां पूरयत्। दशमे वाक्ये वदिष्यन्ति इच्छा पूर्णमाना भवितुम् एव पकरे भेंट राशि यस्मिन् अपि मुद्रा भवान् अर्जनं करोति स्वयं निर्धारितं कुरु। परमज्यै दास्यामि, जलम् अर्पणं करिष्यामि, पुष्पम् अर्पणं करिष्यामि। एकादश वाक्ये वदिष्यन्ति इच्छा पूर्णमाना भवितुम् एव एतस्मिन् मासे एकादश नवीनानां जनानां केनापि माध्यमेन P3Y प्रशिक्षयामि। परमज्यै निवेदनं करिष्यामि यत् एतस्मिन् मार्च् मासस्य भवतः तथा मयि सर्वान् सुखद इच्छान् शीघ्रं पूर्णं भवन्तु। चरणं शरणं गच्छामि।